श्रीमन्नारायणीयं श्रीमोहिनी अवतार श्लोकम् श्यामामृषाभि वयसाभि धनुं ददानीं प्राप्तोऽसि तुङ्गकुसमण्डलपङ्गुरां त्वं पीयूषकुम्भकलकं परिमुच्य सर्वे कृष्णाकुलाद्रदिययुद्वदुरोजकुम्भे सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते या देवी सर्वभूतेषु विष्णुमायेति समस्थिता नमस्तस्यै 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 नमो नमः श्यामां वृषाभि वयसाभि धनुं ददानीं प्राप्तोऽसि तुङ्गकुसमण्डलपङ्गुरां त्वं पीयूषकुम्भकलकं परिमुच्य सर्वे कृष्णाकुलाभ्रदिययुद्वद्रोजकुम्भे श्यामां वृषाभि वयसाभि धनुं ददानीं प्राप्तोऽसि तुङ्गकुसमण्डलपङ्गुरां त्वं पीयूषकुम्भकलकं परिमुच्य सर्वे कृष्णाकुलाभ्रदिययुद्वद्रोजकुम्भे सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते या देवी सर्वभूतेषु विष्णुमायेति समस्थिता नमस्तस्यै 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 नमो नमः श्रीहरे नमः।